ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः गीर्वाणैरथ्यमानो दशमुखनिधनं कोसले शिष्यशृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरदश्मा हृदे पायसाग्र्यम् तल्भुक्त्या तत्पुरं त्रीष्व त्रिषुषु समञ्जातगर्भासुजातो रामस्त्वं लक्ष्मणेन स्वयमधरदेनापि शत्रुघ्ननाम्ना को कौशिकस्य ्रतुवरमविदं लक्ष्मणेनानुयादो यादो, यादो भूस्तादवाजानिकथितमनुद्वन्द्वशान्दाद्वखेदा नृणां त्राणाय बाणै मुनिभजनबलात् ताडकं पाडयित्वा लिप्त्वा स्मादस्त्रजालं मुनिवनमगमो देवसिद्धासमाख्यम् ीचन्द्रावयित्वा महशिरशिशरै अन्यरक्षांसि निग्नन् कल्यां कुर्वन्न कल्याम् पतिपदरजसा प्राप्य वैदेहगेहम् भिन्दानचान्द्रचूडम् धनुरवनिसुधाम् इन्दिरामेव लब्ध्वा राज्यम् प्रातिष्ठधारभिज समं राघुवे सदारे आरुन्धाने भृगुकुलतिलगे सङ्ग्रमय्य स्वदेजो यादे यादो सयोध्यम् सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकधा यदवधि भरदे माधुरस्याधिवासम् तादारब्धोऽभिषेकस्तव किलविभद केकयाधीशपुत्र्या तादोक्त्या यादुगामो वन अनुजवधौ पौरानारुध्यमार्गे गुहनिलयगद स्वम् वा सन्दीर्यगङ्गाम् अधिपदविपुनस्तम्भरद्वाजमारान्नत्वा तत्त्वाक्यखेतोरधिसुखमवस चित्रगूडे गिरीन्द्रे